अरिहंताणं नमो सिद्धाणं नमो आयुर्याणं नमो उवज्झायाणं नमो लोये सवसाहुणं नानादिमहत्वनिर्जितमहत्वकोशमेत्यामसन् व्याजातन्वभिषिञ्चति हजनमिहेत्याविष्कृताशङ्ककैः अच्छाचेतरपिशीतलैः सुमधुरैः तीर्थोपनीतिर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् वं मं हंसं तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि स्वाहा यज्ञानादिमहत्वनिर्जितमहत्वकोशमेत्यामसन् व्याजातन्वभिषिञ्चति हजनमिह त्याविष्कृताशङ्ककैः अच्छाचेतरपिशीतलैः सुमधुरैः तीर्थोपनीतिर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् वं मं हंसं तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामिः परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि स्वाहा बाहुबली भगवान की जय। यज्ञानादि महत्वनिर्जित महत्वकोशमेत्यामसन् व्याजातन्वभिषिञ्चति हजनमिहेत्याविष्कृताशङ्ककैः अच्छाचेतरपिशीतलैः सुमधुरैः तीर्थोपनीतिर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् वं मं हंसं तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामिः परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि स्वाहा यज्ञानादिमहत्वनिर्जितमहत्वकोशमेत्यामसन् व्याजातन्वभिः शिञ्चति हजनमिहेत्याविष्कृताशङ्ककैः अच्छाचेतरपिशीतलैः सुमधुरैः तीर्थोपनीतिर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः हंसः त्रैलोक्यस्वामिनः दिव्यमः पवित्रतरः जलाभिषेकं करोमि स्वाहा यज्ञानादिमहत्वनिर्जितमहत्वकोशमेत्यामसन् व्याजातन्वभिषिञ्चति हजनमिहेत्याविष्कृताशङ्ककैः अच्छाचेतरपिशीतलैः सुमधुरैः तीर्थोपनीतिर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् बाहुबलिस्वामिः परमजनदेवाय दिव्यमः पवित्रतरः जलाभिषेकं करोमि स्वाहा धवलमङ्गलगानरवाङ्कुले जिनगृहे जिननाथमहं यजय ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् बाहुबलिस्वामी परमजनदेवाय जलाभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा ओम जय आकृष्टत्वः ममर्तकैरसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेति तमः स्नापयतिः क्षीराम्बुराशिर्ध्रुवं इत्युद्भावितशङ्कनै बहुशुभैः क्षीरैर्जिनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरैः क्षीराभिषेकाप्तयेः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् वं मं हंसं तन्पं बाहुबलिस्वामी परमजनदेवाय दिव्यमः आकृष्टत्वः ममर्तकैरसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेति तमः स्नापयतिः क्षीराम्बुराशिर्ध्रुवं इत्युद्भावितशङ्कनै बहुशुभैः क्षीरैर्जिनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरैः क्षीराभिषेकाप्तयेः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् बाहुबलिस्वामी परमजनदेवाय दिव्यमः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा क्षीराम्बुराशिर्ध्रुवं इत्युद्भावितशङ्कनै बहुशुभैः क्षीरैर्जिनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरैः क्षीराभिषेकाप्तयेः ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् वं मं हंसं तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा क्षीराभास्रतनं सुमेर्शिखरैः क्षीराभिषेकाप्तयेः हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा जय आकृष्टत्वः ममर्तकैरसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेति तमः स्नापयतिः क्षीराम्बुराशिर्ध्रुवं बाहुबलिस्वामी परमजनदेवाय दिव्यमः धवलमङ्गलगानरवाङ्कुले जिनगृहे जिननाथमहं यजय ॐ ह्रीं श्रीं क्लीं अय्यम् अर्हन् बाहुबलिस्वामी परमजनदेवाय क्षीराभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा ॐ मध्यस्थापितचारु
चारुभूषित महाबृहत्कुम्भीय गन्धामसान् सौरभ्यावृताः चञ्चरीकनचैः पङ्कापनदक्षमां स्वामुद्घोषिदिवः शक्तिमभितः भव्यात्मनाम्बुरिणां गङ्गा व्योमरः योपमेन जगतः मिशं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अयमर्हन् वं वं हंसन्तन्पं हंसः त्रैलोक्यस्वामिनः दिव्यमः हरितचूर्णाभिषेकं करोमि स्वाहा ओम कर्पूर काश्मीरः गरसलवङ्गः प्रेमार्धः प्रियकारणिः प्रियसुतः सम्प्रार्च्यते सन्मतिः हंसः त्रैलोक्यस्वामिनः दिव्यमः हरितचूर्णाभिषेकं करोमि स्वाहा ओम कर्पूर काश्मीरः गरसलवङ्गः प्रेमार्धः प्रियकारणिः प्रियसुतः सम्प्रार्च्यते सन्मतिः ओम ह्रीं श्रीं क्लीं ऐमर्हन् वं वं हंसन्तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः हरितचूर्णाभिषेकं करोमि स्वाहा ओम कर्पूर काश्मीरः गरसलवङ्गः प्रेमार्धः प्रियकारणिः प्रियसुतः सम्प्रार्च्यते सन्मतिः ओम ह्रीं श्रीं क्लीं ऐमर्हन् हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः हरितचूर्णाभिषेकं करोमि स्वाहा धवलमङ्गलगानरवाङ्कुले जिनगृहे जिननाथमहं यज ओम ह्रीं श्रीं क्लीं ऐमर्हन् बाहुबलिस्वामिः परमजनदेवायः हरितचूर्णाभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा ओम मध्यस्थापितचारुभूषितमहाबृहत्कुम्भीयगन्धामसानः सौरभ्यावृताः चञ्चरीकनचैः पङ्कापनदक्षमां स्वामुद्घोषिदिवः शक्तिमभितः भव्यात्मनाम्बुरिणां गङ्गा व्योमरः योपमेन जगतः मिशं जिनं स्नापयत्वः हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः पवित्रतरः अष्टगन्धाभिषेकं करोमि स्वाहा मध्यस्थापितचारुभूषितमहाबृहत्कुम्भीयगन्धामसान् सौरभ्यावृताः चञ्चरीकनचैः पङ्कापनदक्षमां स्वामुद्घोषिदिवः शक्तिमभितः भव्यात्मनाम्बुरिणां गङ्गा व्योमरः योपमेन जगतः मिशं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अयमर्हन् बाहुबलिस्वामी परमजनदेवाय दिव्यमः गन्धाभिषेकं करोमि स्वाहा अमृतोद्भवे अमृतवर्षिणिः अमृतं श्रावय श्रावयः सं सं क्लीं क्लीं ब्लूं ब्लूं द्रां द्रां द्रीं द्रीं द्रावय द्रावयः बाहुबलिस्वामिः परमजनदेवाय दिव्यमः छत्रत्रयधारणं करोमि स्वाहा सत्रातिहारिणिः जिनेश्वराणाम् ओम ह्रीं श्रीं क्लीं अयमर्हन् बाहुबलिस्वामी परमजनदेवाय दिव्यमः पुष्टिं कुरु कुरु नमः स्वाहा अशोकवृक्ष सुरपुष्पवृष्टि दिव्यध्वनिश्चापरभासनञ्च भामण्डलं द्वन्द्वविराधिपत्रं सत्प्रातिहार्याणि जिनेश्वराणां हंसः त्रैलोक्यस्वामिनः दिव्यमः पुष्पवृष्टिं कुरु कुरु नमः स्वाहा अशोकवृक्ष सुरपुष्पवृष्टि दिव्यध्वनिश्चापरभासनञ्च भामण्डलं द्वन्द्वविराधिपत्रं सत्प्रातिहार्याणि जिनेश्वराणां कमलवकलमालोत्पलकल्लारमलिः कुमुदकुर्वद्योतिकाकेतकिनां मरुवचनः मालती चंपकानां ओम श्रीकंडोद्भव कर्दमे सुरुचिरे कर्पूरचूर्णैर्मितैः सम्मिश्रैरतिगिन्दिर्वति कासारकुपादिभिः पातोभिः परिपूर्तेन कलशेन अन्तस्तेनात्मनां शान्त्यर्थं महाशान्तिमन्त्रपठनैर्देवं जिनं स्नापयतोः ओम नमो अर्हते भगवते श्रीमते वृषभादि वर्तमानकला चतुर्विंशतितीर्थङ्करस्वामिनः बाहुबलिस्वामी परमजनदेवायः कठिनकमठोपसर्गः पार्श्वनाथतीर्थङ्करस्वामिनः श्रीमद्रत्नत्रयालङ्कृतायः दिव्य तेजोमूर्ति नमः प्रभामण्डलमण्डितायः द्वादश गणपरिवेष्टितायः शुक्लध्यानपवित्रायः सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परमसुखायः त्रिलोकमहितायः अनंत संसार चक्र प्रमर्दनायः अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखायः सिद्धाय बुद्धाय त्रैलोक्यवशंकरायः सत्यज्ञानायः सत्यब्रह्मणे धरणेन्द्र प्रणामण्डलमण्डितायः उपसर्गविनाशनायः घातिकर्मशंकरायः अजराय अमराय अभवायः चतुसंगस्यः समस्त मुनि आरिका समूहस्यः स्वस्ति श्रीमद् अभिनव चारकीर्ति भट्टारक भट्टाचार्य महास्वामीजी नामधेयस्यः गोष्ठिकुटन्तः समस्त श्रावका श्राविकः भव्य जनानां दिल्ली नगर निवासिनः अमित जैन नामधेयस्यः प्रेरणा जैन नामधेयस्यः कुसुमा जैन नामधेयस्यः राजेंद्र जैन नामधेयस्यः तस्य कुटुंबवर्गाणां जयपुर नगर निवासिनः रमेश कुमार जी जैन नामधेयस्यः लोकेन्द्र जैन नामधेयस्यः योगेन्द्र जैन नामधेयस्यः सुनीता जैन नामधेयस्यः
जैन्नामधेयस्यः सोनिका जैन्नामधेयस्यः आयुषी जैन्नामधेयस्यः रिद्धान् जैन्नामधेयस्यः तस्य कुटुम्बवर्गाणां भिण्ड सागरनगरनिवासिनः अरविन्द जैन्नामधेयस्यः स्मिता जैन्नामधेयस्यः मोक्षा जैन्नामधेयस्यः श्रुता जैन्नामधेयस्यः पाकी जैन्नामधेयस्यः समीर जैन्नामधेयस्यः मनोरमा जैन्नामधेयस्यः अमिता जैन्नामधेयस्यः विभा जैन्नामधेयस्यः भाईजी जैन्नामधेयस्यः तस्य कुटुम्बवर्गाणां मम अस्माकम् अपमृत्युं चिन्दा विदमिन्द हन्तुकामं रतिकामं बलिकामं क्रोधं वैरं पापं वायुधारणं अग्निभयं सर्वशत्रुभयं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वसर्पभयं सर्ववृश्चिकभयं सर्वग्रहभयं सर्वव्याधिं सर्वदोषं सर्वढामरं सर्वपरमन्त्रं सर्वात्मघातं सर्वपरघातं सर्वकुक्षिरोगं सर्वशूलरोगं सर्वशिरोरोगं सर्वाक्षिरोगं सर्वज्वररोगं सर्वनरमारीं सर्वगजमारीं सर्व अश्वमारीं सर्वगोमारीं सर्वमहिषमारीं सर्वाजमारीं सर्वसस्यमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्ममारीं सर्वफलमारीं सर्वपुष्पमारीं सर्वलतामारीं सर्वपत्रमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविषमारीं सर्वक्रूररोगभयवेतलशाकिनी ढाकिनी भयं चिन्दा बिन्द सर्ववेदनीयं सर्वमोहनीयं सर्व अपस्मारं सर्वदुर्भगं ओम सुदर्शन महाराजाधिराजा चक्र विक्रमा सर्व तेजोबला शौर्य वीर्य वशं कुरु कुरु सर्व जनानंदने सर्व राजानंदने सर्व जीवानंदने सर्व गोकुलानंदने सर्व ग्राम नगर खेड करवड़ मडंब पत्तन द्रोणमुख जनानंदने सर्व लोक सर्व देश सर्व वशं सर्वानंदनम सर्व दुःखं दह दह सर्व दुःखं पच पच पाचय अपाचय कुट्ट कुट्ट शीघ्र शीघ्र सर्व वश मान्य हूं फट स्वाहा यत्सकं त्रिशलोकेशो व्याधि व्यसनवर्जितम् अभयं क्षेममारोग्यं स्वस्तिरस्तो विधीयते कल्याणमस्तु कमलामिमके सुदास्तो दीर्घायुरस्तु कुलगोत्र समृद्धिरस्तो आरोग्यमस्तु विहिमतार्थः फलाप्तिरस्तो भद्रं तवास्तु जिनपुङ्गवः भक्तिरस्तो श्रीमज्जैन जनार्जित प्रकटित स्वाध्यायरत्नाकराः सद्धर्मामृत सुश्रुतो लावण्यरत्नाकराः मोक्षद्वार कवाट पाटन पढ़ों प्रध्यानरत्नाकराः भौमो भूरिगुणाकर हो विजेते योगींद्र रत्नाकराः ओम नमो अर्हते भगवते श्रीमते प्रक्षीणा शेषदोष कल्मषायः दिव्य तेजो मूर्ति नमः श्री बाहुबली स्वामिनः श्रीमद् शांतिनाथायः शांतिकरायः सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोग अपमृत्यु विनाशनाय सर्व क्षाम डामर विनाशनाय ओम भ्रां भ्रीं भ्रूं भ्रवं ब्रह चतुसंगस्यः समस्त मुनि आर्का समूहस्यः स्वस्ति श्रीमद् अभिनव चारकीर्ति भट्टारक पट्टाचार्य महास्वामीजी नामधेयस्यः गोष्ठिकुटतः समस्त श्रावका श्राविकः भव्य जनानां दिल्ली नगर निवासिनः अमीश जैन नामधेयस्यः प्रेरणा जैन नामधेयस्यः कुसुमा जैन नामधेयस्यः राजेंद्र जैन नामधेयस्यः तस्य कुटुम्बवर्गाणां जयपुर नगर निवासिनः रमेश कुमार जी जैन नामधेयस्यः लोकेंद्र जैन नामधेयस्यः योगेंद्र जैन नामधेयस्यः सुनीता जैन नामधेयस्यः सोनिका जैन नामधेयस्यः आयुषी जैन नामधेयस्यः रिद्धान् जैन नामधेयस्यः तस्य कुटुम्बवर्गाणां भिण्ड सागर नगर निवासिनः अरविंद जैन नामधेयस्यः स्मिता जैन
नामधेयस्य मोक्षा जैन नामधेयस्य श्रुता नामधेयस्य पाकी जैन नामधेयस्य समीर जैन नामधेयस्य मनोरमा नामधेयस्य अमित नामधेयस्य विभा नामधेयस्य बाईजी जैन नामधेयस्य तस्य कुटुम्बवर्गाणाम् उपस्थिता समस्त श्रावका श्राविकः भव्यजनानां मम अस्माकं समस्त दुरितग्रहव्याधिः आदित्य सोम अंगारक बुध गुरु शुक्र शनि राहु केतुश्च आदित्यादि नवग्रह दोष परिहारार्थं कुरुग्रह सर्व शांतिं कुरुग्रो तुष्टिं कुरुग्रो पुष्टिं कुरुग्रो आयुरारोग्यं कुरुग्रो आयुष्यं वरदे वरदे स्वाहा संपूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञां करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र क्षेमं सर्वप्रजानां प्रभोत बलवान् धार्मिको भूमिपालः काले काले च सूरुष्टिम् इतरतमगभां यादियो यान्तनाशनं दुर्भिक्षं चोरमारिः क्षणमपि जगतान्मास्मभूत जीवलोके है जैनेन्द्रं धर्मचक्रं प्रभव सततं सर्वसज्ञ प्रदाये है प्रध्वस्तगातिकर्मणः केवल ज्ञानभास्कराः कुर्वन्त जगतशान्तिं हे वृषभाध्याय जिनेश्वराः कुर्वन्त जगतशान्तिं हे वृषभाध्याय जिनेश्वराः कुर्वन्त जगतशान्तिं हे वृषभाध्याय जिनेश्वराः ओम नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्जायाणं नमो लोये सवसावणं जय बल बाहुबली भगवान की जय। ओम ह्रीं श्रीं क्लीं अयम अर्हन् बाहुबली स्वामी परमजनदेवाय शांति मंत्र पठनेभ्यो दिव्यमाः अर्घ्यं निर्वपामिति स्वाहा पंच परम पद भज सुकलीज पहली आरती श्री जिन राजा भवदधि पारवतार जिहाजा दूसरी आरती से धन के रे सुमरन करत मिटे भव फेरे तीसरी आरती सूर मुनिंद जन्म मरण दुख दूर करिंद चौथी आरती श्री उवझाय दर्शन देखत पाप पलाय पांचमी आरती साधु तिहारी कुमति विनाशन शिव अधिकारी छठी 11 प्रतिमाधारी श्रावक बंधो आनंदकारी सातमी आरती श्री जिनवाणी ज्ञानक स्वर्ग मुक्ति सुख धानी आठमी आरती बाहुबली स्वामी करे तपस्या ओह मोक्षगामी पूजा करके आरती कीजे अपनो जन्म सफल कर लीजे जो कोई आरती करे करावे सुर नर नारी अमर पद पावे जो कोई आरती करे करावे सुर नर नारी अमर पद पावे यह विधि मंगल आरती कीजे पंच परम पद भज सुख लीजे। ओम ह्रीं श्रीं क्लीं अयम श्रीमद् बाहुबली स्वामी हे परमजनदेवाय दिव्यमाः पूर्णार्घ्यं निर्वपामि ते स्वाहा।